दशमस्कन्धः अथ पंचत्रिंशोऽध्यायः 35th chapter युगलगीतम्। श्रीशुक उवाच गोप्य कृष्णे वनं याते ममनुद्धृत चेतसः लीला प्रगायन्त्यो दुःखेन वासरान् गोप्य ऊचुः वामबाहुकृत वामकपोलो वल्गिदभ्रुरधरार्पितवेणुम् कोमलाङ्गुलिभिराश्रितमार्गम् गोप्यैरयति यत्र मुकुन्दः यो मया नवनीता सह सिद्धैः निस्पितास्तदुपधार्य सलज्जाः काममार्गण समर्पित चित्ताः अश्वलं ययुरपस्मृतनीव्यः अन्तचिद्रमबलाशृणुतेदम् हारहासौरसि स्थिरविद्युत् नन्दसूनुरयमार्तजनानाम् सर्वदा यैः कूजितवेणुः
धर्मदो यदि पूजितवेणुः धर्मदो यदि पूजितवेणुः अन्तचित्रकमलाश्रुतेदम् आरहासौरसिस्थिरविद्युत् नन्दसूनुनयमार्तजनानां धर्मदो यदि पूजितवेणुः वृन्दशो व्रजवृषामृगगावो वृन्दशो व्रजवृषामृगगावो वृन्दशो व्रजवृषामृगगावो वेणुवाद्यहृतचेतस आरात् वेणुवाद्यहृतचेतस आरात् वेणुवाद्यहृतचेतस आरात् दन्तदष्टकवलाधृतकर्णा दन्तदष्टकमलाधृतकर्णा दन्तदष्टकमलाधृतकर्णा लिखितचित्रनिवासन् निद्रिता लिखितचित्रनिवासन् निद्रिता लिखितचित्रनिवासन् वृन्दशो व्रजवृषामृगगावो वेणुवाद्यहृतचेतस आरात् दन्तदष्टकमलाधृतकर्णा निद्रिता लिखितचित्रनिवासन् बर्हिणस्तबकधातुपलाशैः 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 बद्धमल्लपरिवर्धविडम्बः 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 तर्हि चित्सबल आलिस गोपैः करिचित्सफल आलिसगोपैः करिचित्सफल आलिसगोपैः दासमाह्वयति यत्र मुकुन्दः दासमाह्वयति यत्र मुकुन्दः दासमाह्वयति यत्र मुकुन्दः बर्हिणस्तबकधातुपलाशैः बद्धमल्लपरिवर्धविडम्बः करिचित्सफल आलिसगोपैः दासमाह्वयति यत्र मुकुन्दः तर्हि भग्नगतयः सरितो वै तर्हि भग्नगतयः सरितो वै तर्हि भग्नगतयः सरितो वै तत्पदाम्बुजरजो निलनीतम् तत्पदाम्बुजरजो निलनीतम् तत्पदाम्बुजरजो निलनीतम् स्निहयतीर्वयमिवा बहुपुण्याः स्मृहयतीर्वयमिवा बहुपुण्याः स्मृहयतीर्वयमिवा बहुपुण्याः प्रेम वेपितभुजास्ति नितापः प्रेम वेपितभुजास्ति नितापः प्रेम वेपितभुजास्ति नितापः तर्हि भग्नगतयः सरितो वै तत्पदाम्बुजरजो निलनीतम् स्पृहयतीर्वयमिवा बहुपुण्याः प्रेम वेपितभुजास्ति नितापः अनुचरैः समनुवर्णितवीर्य अनुचरैः समनुवर्णितवीर्य अनुचरैः समनुवर्णितवीर्य आदिपुरुषैवाचलभूतिः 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 मनचरो गिरितटेषु चरन्तिः वनचरो गिरितटेषु चरन्ति वनचरो गिरितटेषु चरन्ति वेणुनाह्वयति दासयदाहि वेणुनाह्वयति
स्वयदा हि वेणुनामयति स्वयदा हि अनुचरैः समनुवर्णितवीर्य आदिपूरुषैवाचलभूतिः वनचरो गिरितटेषु चरन्ति वेणुनामयति स्वयदा हि वनलतास्तरव आत्मनि विष्णुम् वनलतास्तरव आत्मनि विष्णुम् वनलतास्तरव आत्मनि विष्णुम् व्यञ्जयन्त्यैव पुष्पफलाढ्याः व्यञ्जयन्त्यैव पुष्पफलाढ्याः व्यञ्जयन्त्यैव पुष्पफलाढ्याः प्रणतभारविटपामधुधाराः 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 प्रेमहृष्टगणवत्सृजुस्म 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 वनलतास्तरव आत्मनि विष्णुम् व्यञ्जयन्त्यैव पुष्पफलाढ्याः प्रणतभारविटपामधुधाराः प्रेमहृष्टगणवत्सृजुस्म तिलको वनमाला दर्शनीयतिलको वनमाला दर्शनीयतिलको वनमाला दर्शनीयतिलको वनमाला दर्शनीयतिलको वनमाला दर्शनीयतिलको वनमाला दिव्यगन्धतुलसी मधुमत्तैः दिव्यगन्धतुलसी मधुमत्तैः दिव्यगन्धतुलसी मधुमत्तैः अलिकुलैरलघुगीतमभीष्टम् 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 आद्रियन्यैः सन्धितवेणुः आद्रियन्यैः सन्धितवेणुः आद्रियन्यैः सन्धितवेणुः दर्शनीयतिलको वनमाला दिव्यगन्धतुलसी मधुमत्तैः अलिकुलैरलघुगीतमभीष्टम् आद्रियन्यैः सन्धितवेणुः सरसि सारसहंसविहङ्गाः सरसि सारसहंसविहङ्गाः सरसि सारसहंसविहङ्गाः चारुगीतहृतचेतसहेत्य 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 हरिमुपासतते यतचित्ता हरिमुपासते यतचित्ता हरिमुपासते यतचित्ता अन्तमीलितदृशो धृतमौनाः अन्तमीलितदृशो धृतमौनाः अन्तमीलितदृशो धृतमौनाः सरसि सारसहंसविहङ्गाः चारुगीतहृतचेतसहेत्य हरिमुपासते यतचित्ता अन्तमीलितदृशो धृतमौनाः सह बलस्त्रगवतं सविलासः सहबलस्रगवनं सविलासः सहबलस्रगवनं सविलासः सानुसूक्षितिभृतो व्रजदेव्यः
सानुशुक्षितिभृतो व्रजदेव्यः सानुशुक्षितिभृतो व्रजदेव्यः हर्षयन्यर्हि वेणुरवेण हर्षयन्यर्हि वेणुरवेण हर्षयन्यर्हि वेणुरवेण यातहर्ष उपरम्भति विश्वम् जातहर्षौ परम्भति विश्वम् जातहर्षौ परम्भति विश्वम् सह परस्सगतं सविलासः सानुशुक्षितिभृतो व्रजदेव्यः हर्षयन्यर्हि वेणुरवेण जातहर्षौ परम्भति विश्वम् महदतिक्रमणशङ्कितचेता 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 मन्दमन्दमनुगर्जति मेघः मन्दमन्दमनुगर्जति मेघः मन्दमन्दमनुगर्जति मेघः सुहृदमभ्यवर्षत्सु मनोभिः सुहृदमभ्यवर्षत्सु मनोभिः सुहृदमभ्यवर्षत्सु मनोभिः छायया च विदधत्प्रतपत्रम् छायया च विदधत्प्रतपत्रम् छायया च विदधत्प्रतपत्रम् महदतिक्रमणशङ्कितचेता मन्दमन्दमनुगर्जितमेघः सुहृदमभ्यवर्षत्सु मनोभिः छायया च विदधत्प्रतपत्रम् विविधगोपचरणेषु विदग्धो विविधगोपचरणेषु विदग्धो विविधगोपचरणेषु विदग्धो वेणुवाद्यौरुदानि च शिक्षाः वेणुवाद्यौरुदानि च शिक्षाः वेणुवाद्यौरुदानि च शिक्षाः तव सुतः सति यदाधरबिम्बे तव सुतः सति यदाधरबिम्बे तव सुतः सति यदाधरबिम्बे तत्त्ववेणुरणयत् स्वरजातिः दत्तवेणुरणयन् स्वरजातिः दत्तवेणुरणयन् स्वरजातिः विविधगोपचरणेषु विदग्धो वेणुवाद्यौरुधानि च शिक्षाः तव सुतः सति यदाधरबिम्बे दत्तवेणुरणयन् स्वरजातिः सवनशस्तदुपधार्य सुरेशाः सवनशस्तदुपधार्य सुरेशाः सवनशस्तदुपधार्य सुरेशाः चक्रशल्व परमेष्टि पुरोगाः चक्रशर्वपरमेष्टि पुरोगाः चक्रशर्वपरमेष्टि पुरोगाः कवय आनत कंदर चित्ताः कवयानतकन्धरचित्ताः कवयानतकन्धरचित्ताः कष्मलं ययुरनिश्चिततत्त्वाः कष्मलं ययुरनिश्चिततत्त्वाः कष्मलं ययुरनिश्चिततत्त्वाः सवनशस्तमुपधार्य सुरेशाः शक्रशर्वपरमेष्टि पुरोगाः कवयानतकन्धरचित्ताः कष्मलं ययुरनिश्चिततत्त्वाः निजपदाब्जदलै ध्वजवज्र निजपदाब्जदले ध्वजवज्र निजपदाब्जदले ध्वजवज्र नीरजाकुशविचित्रललाभैः नीरजाङ्कुशविचित्रललाभैः नीरजाङ्कुशविचित्रललाभैः व्रजभुवः शमयन् कुरतोदम् व्रजभुवः शमयन् कुरतोदम्
व्रजभुवश्रमयन् कुरतोदम् बाष्पधुर्यगतिरीडितवेणुः भस्मधुर्यगतिरीडितवेणुः भस्मधुर्यगतिरीडितवेणुः निजपदाब्जदलैर्ध्वजवज्र नीरजाङ्कुशविचित्रललामैः व्रजभुवश्रमयन् कुरतोदम् भस्मधुर्यगतिरीडितवेणुः व्रजति तेन वयं सविलास व्रजति तेन वयं सविलास व्रजति तेन वयं सविलास वीक्षणार्पितमनोभववेगाः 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 कुजगतिं गमिता न विदामः कुजगतिं गमिता न विदामः कुजगतिं गमिता न विदामः कष्मलेन कबरं वसनं वा कस्मलेन कबरं वसनं वा कस्मलेन कबरं वसनं वा व्रजति तेन वयं सविलासः वीक्षणार्पितमनोभववेगाः कुजगतिं गमिता न विदामः कस्मलेन कबरं वसनं वा मणिधर क्वचिदागणयन् गा मणिधर क्वचिदागणयन् गा मणिधर क्वचिदागणयन् गा मालयादयितगन्धतुलस्याः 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 प्रणयिनोऽनुचरस्य कदांसे प्रणयिनानुचरस्य कदांसे प्रणयिनानुचरस्य कदांसे प्रक्षिपभुजमगायत यत्र प्रक्षिपन् भुजमगायत यत्र प्रक्षिपन् भुजमगायत यत्र मणिधर क्वचिदागणयन् गा मालयादयितगन्धतुलस्याः प्रणयिनानुचरस्य कदांसे प्रक्षिपन् भुजमगायत तत्र फणितवेणुरववञ्जितचित्ताः पठितवेणुरववञ्चितचित्ताः पठितवेणुरववञ्चितचित्ताः कृष्णमन्वसत कृष्णगृहिण्यः कृष्णमन्वसत कृष्णगृहिण्यः कृष्णमन्वसत कृष्णगृहिण्यः कुलगणार्णमनुगत्य हरिण्यो कुलगणार्णमनुगत्य हरिण्यो कुलगणार्णमनुगत्य हरिण्यो गोपिका इव विमुक्तगृहाशाः गोपिका इव विमुक्तगृहाशाः गोपिका इव विमुक्तगृहाशाः पठितवेणुरववञ्चितचित्ताः कृष्णमन्वसत कृष्णगृहिण्यः गुणगणार्णमनुगत्य हरिण्यो गोपिका इव विमुक्तगृहाशाः कुन्दधाम कृतकौतुकवेषो कुन्दधाम कृतकौतुकवेषो कुन्दधाम कृतकौतुकवेषो गोपगोधनवृतो यमुनायाम् गोपगोधनवृतो यमुनायाम् गोपगोधनवृतो यमुनायाम् नन्दसूनुरनघे तव वत्सो नन्दसूनुरनघे तव वत्सो नन्दसूनुरनघे तव वत्सो नर्मदप्रणयिनां विजहार नर्मदप्रणयिनां विजहार नर्मदप्रणयिनां विजहार कुन्दधाम कृतकौतुकवेषो गोपगोधनवृतो यमुनायाम् नन्दसूनुरनघे तव वत्सो नर्मद
मदः प्रणयिनां विजहार मन्दवायुरुपवात्यनुकूलम् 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 मानयन्मलयजस्पर्शेन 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 वन्दितस्तमुपदेवगणाय वन्दितस्तमुपदेवगणाये वन्दितस्तमुपदेवगणाये वाद्यगीतबलिभिः परिवव्रुः वाद्यगीतबलिभिः परिवव्रुः वाद्यगीतबलिभिः परिवव्रुः मन्दवायुरुपवात्यनुकूलम् मानयन्मलयजस्पर्शेन वन्दितस्तमुपदेवगणाये वाद्यगीतबलिभिः परिवव्रुः वत्सलो व्रजगवां यदगध्रो वत्सलो व्रजगवां यदगध्रो वत्सलो व्रजगवां यदगध्रो मन्यमानचरणपतिवृद्धैः वन्यमानचरणः पथिवृद्धैः वन्यमानचरणः पथिवृद्धैः कृत्स्नगोदनमुपोह्य दिनान्ते कृत्स्नगोधनमुपोह्य दिनान्ते कृत्स्नगोधनमुपोह्य दिनान्ते गीतवेणुरनुगेडितकीर्तिः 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 वत्सलो व्रजगवां यदगध्रो वन्द्यमानचरणः पथिवृद्धैः कृत्स्नगोधनमुपोह्य दिनान्ते गीतवेणुरनुगेडितकीर्तिः उत्सवं श्रमरुचापि तृषीणाम् उत्सवं समरुचापि दृशीणाम् उत्सवं समरुचापि दृशीणाम् उन्नयन् खुररजश्चुरितस्त्रक् उन्नयन् कुररजश्चुरितस्रक् उन्नयन् कुररजश्चुरितस्रक् नित्सयेति सुहृदाशिषयेष इत्सयेति सुहृदाशिषयेष इत्सयेति सुहृदाशिषयेष देवकी जठरभूरुडुराजः देवकी जठरभूरुडुराजः देवकी जठरभूरुडुराजः उत्सवं समरुचापि दृशीणाम् उन्नयन् कुररजश्चुरितस्रक् दित्सयेति सुहृदाशिषयेष देवकी जठरभूरुडराजः मदविघूर्णितलोचन ईशन् मदविघूर्णितलोचन ईशन् मदविघूर्णितलोचन ईशन् मानदस्व सुहृदा वनमाली मानदस्व सुहृदामनमाली मानदस्व सुहृदामनमाली मदर पाण्डुवदनो मृदुगण्डम् पाण्डुवदनो मृदुगण्डम् पाण्डुवदनो मृदुगण्डम् पण्डयन् कनककुण्डललक्ष्म्या मण्डयन् कनककुण्डललक्ष्म्या मण्डयन् कनककुण्डललक्ष्म्या मदविघूर्णितलोचन ईशन् मानदस्व सुहृदामनमाली वदर पाण्डुवदनो मृदुगण्डम् मण्डयन् कनककुण्डललक्ष्म्या यदुपतेर्द्विरदराजविहारो यदुपतिर्विरदराजविहारो यदुपतिर्विरदराजविहारो यामिनी पतिरिवैष दिनान्ते यामिनी पतिरिवैष दिनान्ते यामिनी पतिरिवैष दिनान्ते मुदितवक्त्र उपयाति दुरन्तम्
मुदितवत्र उपयाति दुरन्तम् मुदितवत्र उपयाति दुरन्तम् मोचयन् रजगवां दिनतापम् मोचयन् व्रजगवां दिनतापम् मोचयन् व्रजगवां दिनतापम् विदुपतिर्विरदराजविहारो यामिनीपतिर्वैशदिनान्ते मुदितवत्र उपयाति दुरन्तम् मोचयन् व्रजगवां दिनतापम् श्रीशुक उवाच श्रीशुक उवाच एवं व्रजस्त्रियो राजन् एवं व्रजस्त्रियो राजन् एवं व्रजस्त्रियो राजन् लीलानुगायति कृष्णलीलानुगायति कृष्णलीलानुगायति विरेहस्सु तच्चित्ताः प्रेमिरेऽस्तु तच्चित्ताः प्रेमिरेऽस्तु तच्चित्ताः तन्मनस्का महोदयाः तन्मनस्कामहोदयाः तन्मनस्कामहोदयाः श्रीशुक उवाच एवं व्रजस्त्रियो राजन् कृष्णलीलानुगायति प्रेमिरेऽस्तु तच्चित्ताः तन्मनस्कामहोदयाः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः इति श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वृन्दावनक्रीडायां पूर्वार्धे वृन्दावनक्रीडायाम् पूर्वार्धे वृन्दावनक्रीडायाम् गोपिकायुगलगीतं नाम पञ्चस्त्रिंशोऽध्यायः गोपिकायुगलगीतं नाम पञ्चस्त्रिंशोऽध्यायः गोपिकायुगलगीतं नाम पञ्चस्त्रिंशोऽध्यायः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे